नमो भगवते वासुदेवाय। राजोवाच यानि यानीह कर्माणि यैर्यैः स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः। द्रुमिल उवाच यो वा अनन्तस्य गुणाननन्ताननुक्रमिष्यन् स तु बालबुद्धिः रजांसि भूमेर्गणयेत् कथञ्चित् कालेन नैवाखिलशक्तिधाम्नः। भूतैर्यदा पञ्चभिरात्मसृष्टैः पुरं विराजं विरचय्य तस्मिन् स्वांशेन विष्टः पुरुषाभिधानमवाप नारायण आदिदेवः। यत्काययेष भुवनत्रयसन्निवेशो यस्येन्द्रियैस्तनुभृतामुभयेन्द्रियाणि ज्ञानं स्वतः श्वसनतो बलमोज ईहा सत्त्वादिभिः स्थितिलयोद्भव आदिकर्ता। आदावभूच्छतधृतिरजसास्य सर्गे विष्णुस्थितौ क्रतुपतिर्द्विजधर्मसेतुः रुद्रोऽप्ययाय तमसा पुरुषः स आद्य इत्युद्भवस्थितिलयाः सततं प्रजासु। धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नरऋषिप्रवरः प्रशान्तः नैष्कर्म्यलक्षणमुवाच चचार कर्मयोऽद्यापि चास्तऋषिवर्यनिषेविताङ्घ्रिः। इन्द्रो विशङ्क्य मम धाम जिघृक्षतीति कामन्ययुङ्क्तसगणं स बदर्युपाख्यम् गत्वाप्सरो गणवसन्तसुमन्दवातैस्त्रीप्रेक्षणेषुभिरभिद्यत तन्महिज्ञः। विज्ञाय शक्रकृतमक्रममादिदेवः प्राह प्रहस्य गतविस्मय एजमानान् मा भैष्टभो मदनमारुतदेववध्वो गृह्णीत नो बलिमशून्यमिमं कुरुध्वम्। इत्थं ब्रुवत्य भजदे नरदेवदेवाः सव्रीडनं रशिरसः सघृणं तमूचुः। नैतद्विभो त्वयि परे विकृते विचित्रं स्वारामधीरनिकरानतपादपद्मे त्वां सेवतां सुरकृता बहवोऽन्तरायास्वौ को विलङ्घ्य परमं व्रजतां पदन्ते। नान्यस्य बर्हिषि बलेन ददतः स्वभागान् धत्ते पदं त्वमविताय दिविघ्नमूर्ध्नि। क्षुत्रित्रिकालगुणमारुतजैह्यशैस्न्यानस्मानपारजलधीनतितीर्य केचित् क्रोधस्य यान्ति विफलस्य वशं पदे गोर्मज्जन्ति दुश्चरतपश्च वृथोत्सृजन्ति। इति प्रगृणतान् तेषां स्त्रियोऽत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां स्वर्चिताः कुर्वतीर्विभुः। ते देवानुचरा दृष्ट्वा स्त्रियः श्रीरिव रूपिणीः गन्धेन मुमुहुस्तासां रूपौदार्यः तश्रियः। तानाह देवदेवेशः प्रणतान् प्रहसन्निव आसामेकतमां वृङ्ध्वं सवर्णां स्वर्गभूषणाम्। ओमित्यादेशमादाय नत्वा तं सुरवन्दिनः उर्वशीमप्सरश्रेष्ठां पुरस्कृत्य दिवं ययुः। इन्द्रायानम्य सदसि शृण्वतान् त्रिदिवौकसाम् ऊचुर्नारायणबलं शक्रस्तत्रास विस्मितः। हंसस्वरूप्यवदच्युत आत्मयोगं दत्तः कुमारऋषभो भगवान् पितानः। विष्णुः शिवाय जगतां कलयावतीर्णस्तेनाहृता मधुभिदाश्रुतयो हयास्ये। गुप्तोऽप्यजे मनुरिलौषधयश्च मात्स्ये क्रौडे हतोदिति च उद्धरताम्भसः क्ष्माम्। कौर्मे धृतोद्रिरमृतोन्मथने स्वपृष्ठे ग्राहात् प्रपन्नमिभराजममुञ्चदार्तम्। संस्तुन्वतोऽब्धिपतिताञ्छ्रमणान् ऋषेंश्च शक्रञ्च वृत्रवधतस्तमसि प्रविष्टम्। देवस्त्रियोऽसुरगृहे पिहिता अनाथा जघ्ने सुरेन्द्रमभयाय सतां नृसिंहे। देवासुरे युधि च दैत्यपतीन् सुरार्थे हत्वान्तरेषु भुवनान्यदधात् कलाभिः।
भूत्वाथ वामन इमामहरद्बले हेक्ष्मां याज्ञाच्छलेन समदाददिते सुतेभ्यः निःक्षत्रियामकृतगाञ्चत्रिः सप्तकृतो रामस्तु हैहयकुलाप्यज भार्गवाग्निः सोऽब्धिं बबन्ध दशवक्त्रमहंसलङ्कं सीतापतिर्जयति लोकमलघ्नकीर्तिः भूमेर्भरावतरणाय जदुष्वजन्मा जातः करिष्यति सुरैरपि दुष्कराणि वादैर्विमोहयति यज्ञकृतोतदर्हान् शूद्रान् कलो क्षितिभुजोऽन्यः निष्यदन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरीणि भूरि यशसो वर्णितानि महाभुजा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामेकादशस्कन्धे चतुर्थोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।